शाब्दबोधं प्रति वृत्तिज्ञानं हेतुः इति वृत्तिवैशिष्ट्यं च सम्बन्धद्वयेन भवति इति च प्रतिपादितं भवति। तस्य प्रयोजनम् उच्यते। एवंविध सम्बन्धद्वयस्वीकारस्य प्रयोजनम् उच्यते। तेन अगृहीतशक्तिकस्य न शाब्दबोधः इति। अगृहीतशक्तिकस्य शाब्दबोधः न भवति। पूर्वमेव उक्तं येन शक्तिः न गृहीता तस्य शाब्दबोधः न भवति। कुत इति चेत् तत्र संस्कारः नास्ति। येन शक्तिः पूर्वं न गृहीतः तस्य खडपदश्रवणेऽपि संस्कारत्व अभावात् पूर्वं संस्कारः न जातः इत्यतः तस्य शाब्दबोधः न भवति। तद्वत् विस्मृतशक्तिकस्य शाब्दबोधः न भवति। विस्मृतशक्तिकस्य येन शक्तिः विस्मृता तस्यापि शाब्दबोधः न भवति। कुतः? शक्तिः गृहीता परन्तु शक्तिः विस्मृता। तदा अतः संस्कारः न उद्बुद्धः भवति। यस्य संस्कारः उद्बुद्धः भवति तस्यैव वाक्यार्थबोधः। ये अत्र तु संस्कारस्य स्मरण अभावात् संस्कारः न उद्बुद्धः भवति इत्यतः विस्मृतशक्तिकस्यापि शाब्दबोधः न भवति। तद्वत् नापि तत्पदम् अजानतः तद् द्वितीयसम्बन्धस्य प्रयोजनं। स्व आश्रय इति द्वितीयसम्बन्धः उक्तः। तस्य प्रयोजनं खडपदम् अजानतः इति। खडपदश्रवणेऽपि कस्यचन खडस्य बोधः न जायते। कुतः? खडशब्दः अनेन इतः पूर्वं न श्रुतः। अतः खडशब्दस्य ज्ञानं तस्य नास्ति। अस्माभिः बहूनां शब्दानां श्रवणं वर्तते। तत्र सर्वत्रापि शाब्दबोधः न जायते। कुतः? तस्य सः शब्दः इतः पूर्वं न श्रुतः। तादृशस्य पुरुषस्यापि शाब्दबोधः न जायते वृत्तिविषयत्व अभावात्। किञ्च खडपदार्थत्वेन उपस्थितस्य आकाशस्य बोधः न भवति। खडपदार्थत्वेन उपस्थितस्य आकाशस्य बोधो न भवति। खडशब्दः उच्चारितः, खडशब्दः श्रुतः, तेन आकाशस्य शाब्दबोधो न भवति इति। खडशब्दे उच्चार्यते खडं कथम् आकाशस्य बोधः इति चेत् खडशब्दे उच्चार्यते खडं कथम् आकाशस्य बोधः इति चेत् शब्दगुणकं भवति आकाशम्। एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकम् इति च वर्तते। शब्दगुणकं वर्तते आकाशम्, एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकम् इति च नियमः वर्तते। तथा च खडशब्दः केनचित् उच्चारितः, अन्येन खडशब्दः श्रुतः, तदानीं तस्य आकाशस्य शब्दगुणकत्वात् अन्यस्य आकाशस्य स्मरणं भवति। आकाशस्य स्मरणं भवति। अतः इदानीम् उद्बुद्ध एव आकाशस्य स्मरणं भवति। उद्बुद्धः स्मरणम् उद्बुद्धः भवति। तस्य कथं बोधः स्यात्? शाब्दबोधः स्यात् आकाशस्य। आकाशस्य बोधो न स्यात् इत्युच्यते। आकाशस्य खडशब्दात् शाब्दबोधः न भवति इत्येव। खडशब्दात् आकाशस्य शाब्दबोधः न भवति इति। कुतः खडशब्दात् आकाशस्य बोधः न भवति? खडपदं खडत्वावच्छिन्ने शक्तम् इत्येवं शक्तिः गृहीता। खडपदं खडत्वावच्छिन्ने शक्तम् इत्येव शक्तिः गृहीता। न तु खडपदम् आकाशावच्छिन्नत्वे शक्तम् इति। खडपदम् आकाशावच्छिन्नत्वे शक्तम् इति कुत्रापि न शक्तिः गृहीता। अतः खडपदात् आकाशस्य ग्रहणं न भवति। आकाशस्य शाब्दबोधः न भवति स्वविषयकत्व अभावात्।
स्वाश्रयपदवृत्तित्व अभावात् स्वाश्रयपदवृत्तिः खडाश्रयवृत्तित्वं कुत्र नास्ति आकाशे नास्ति खडपदात् खडत्वप्रकारकबोधः अथवा खडत्वावच्छिन्नबोधः जायते न तु आकाशत्वावच्छिन्नबोधः इति खडत्वावच्छिन्नबोधः एव जायते न तु आकाशत्वावच्छिन्नबोधः इति आकाशस्य शाब्दबोधः न जायते तद्वदेव तद् जनकतया उपस्थितस्य चैत्रादेः बोधः जनकतया खडशब्दजनकतया उपस्थितस्य तत्कर्तुः देवदत्तादेः बोधः न जायते देवदत्तेन खडः इति उच्चारितः एवञ्च खडोच्चारणस्य कर्ता भवति देवदत्तः तथापि देवदत्तस्य बोधः न जायते अथवा चैत्रस्य बोधः न जायते कुतः खडपदं खडत्वावच्छिन्ने शक्तं न तु चैत्रावच्छिन्ने शक्तम् अतः आकाशस्य बोधो न जायते उच्चारयितुः चैत्रादेः अपि बोधः न जायते इदानीं वाक्यशाब्दबोधार्थं वृत्तिविशिष्टज्ञानम् आवश्यकम् इत्युक्तं तादृशवृत्तिविशिष्टज्ञाने वैशिष्ट्यम् उद्बुद्धसंस्कारः इत्युक्तम् उद्बुद्धसंस्कारः संस्कारः यदा उद्बुद्धः भवति तदानीमेव शाब्दबोधः इत्युक्तं संस्कारः अस्ति इत्यत्र किं प्रमाणम् इति चेत् तदुच्यते संस्कारकल्पिका च वृत्तिस्मृतिरेव शाब्दबुद्धिरेवेति तु अन्यदेतत् संस्कारकल्पिका च संस्कारकल्पिका संस्कारः कल्प्यते अनया इति संस्कारकल्पिका संस्कारः कल्प्यते अनया इति संस्कारकल्पिका का सा वृत्तिस्मृतिः वृत्तिस्मृतिः संस्कारकल्पिका खडपदश्रवणे वृत्तिस्मरणं भवति वृत्तिस्मरणं भवति वृत्तिस्मरणदर्शनात् संस्कारः तस्य जातः इति अनुमीयते इत्यर्थः केनचित् उच्चारिते खडशब्दे श्रुते वृत्तिस्मरणं भवति अपरस्य श्रोतुः वृत्तिस्मरणं भवति यदि वृत्तिस्मरणं जायते तर्हि संस्कारः पूर्वम् आवश्यकः वृत्तेः संस्कारः पूर्वम् आवश्यकः एवं वृत्तिस्मरणरूपकार्यदर्शनात् संस्काररूपकारणम् अनुमीयते इति भावः वृत्तिस्मृतिरूपकार्यदर्शनात् संस्काररूपकारणम् अनुमीयते पुनरपि तत्र कारणं बोधजनकत्वं बोधजनकत्वमेव अस्तु इति खडशब्दे उच्चार्यते कम्बुग्रीवादिमत्पदार्थस्य बोधः जायते यदि बोधः जायते तर्हि तत्र वृत्तिस्मरणम् अस्ति इति बोधरूपकार्येण वृत्तिस्मरणरूपकार्यस्य अनुमानं वृत्तिस्मरणरूपकार्येण च जातस्य संस्कारस्य अनुमानम् इति संस्कारो जातः अतः वृत्तेः स्मरणं भवति वृत्तेः स्मरणात् शाब्दबोधरूपं कार्यमपि जायते इति शाब्दबोधरूपात् कार्यात् वृत्तिस्मृतिः अनुमीयते वृत्तिस्मृतिरूपकार्यात् संस्कारश्च अनुमीयते इत्युक्तं भवति तथा च एतावत्पर्यन्तं शाब्दबोधे वृत्तिविशिष्टज्ञानं हेतुः इति कार्यकारणभावः उक्तः येन प्रकारेण वृत्तिवैशिष्ट्यज्ञानं तेनैव प्रकारेण शाब्दबोधः जायते शाब्दबोधं प्रति तादृशेन रूपेण एव वृत्तिविशिष्टज्ञानम् आवश्यकम् इति तद्धर्मावच्छिन्न वृत्तिविषयकशाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्तिविशिष्टज्ञानम् आवश्यकम् इति कार्यकारणभावः उक्तः अथ वृत्तिविचारः उच्यते शक्तिविचारः वृत्तिविचारे अन्तर्भवति अतः प्रथमं वृत्तिविचारः उच्यते
ശബ്ദാർത്ഥോഭയനിഷ്ഠ സംബന്ധ വൃത്തി. ശബ്ദാർത്ഥോഭയനിഷ്ഠ സംബന്ധ പൂർവമേവ ഉക്തം. ശബ്ദബോധ ഔപായികത്വേ സതി സംബന്ധത്വം വൃത്തിത്വം ഇതി. വൃത്തി ശബ്ദ അത്ര ശബ്ദബോധവിഷയെ ശബ്ദ അർത്ഥ ശബ്ദാർത്ഥ ഉഭയനിഷ്ഠത്വം ഭവതി. കസ്യ ഉഭയനിഷ്ഠഃ വൃത്തിഃ ഇതി. ഉഭയസംബദ്ധഃ വൃത്തിഃ ഇതി. സാ ച വൃത്തിഃ ത്രിധാ. സാ വൃത്തിഃ ത്രിധാ വിഭജ്യത്തെ. ധാപ്രത്യയസ്യ പ്രകാരः അർത്ഥः ത്രിപ്രകാരേണ വിഭജ്യത്തെ. പ്രകാരः സാമാന്യസ്യ भेदकः धर्मः किमुच्यते? धाप्रत्ययेन उच्यते, प्रकार इत्यनेन उच्यते. त्रिधा इत्यस्य धाप्रत्ययस्य प्रकारत्वम् अर्थः. प्रकारता नाम का इति चेत् सामान्यस्य भेदकल्पना येन क्रियते. भेदकृत् धर्मः प्रकार इत्युच्यते. अतएव विशेषणम् इत्युच्यते. विशेषणमेव भेदं करोति. सामान्यस्य विशेषः भेदं करोति. विशेषणमेव केन उच्यते? प्रकार इत्यनेन उच्यते. अतएव घटत्वप्रकारः इत्यादि अस्माभिः उच्यते. त्रिधा भवति. शक्तिः लक्षण व्यञ्जन चेति. सा पूर्वोक्ता वृत्तिः शक्तिः लक्षण व्यञ्जन इति त्रिप्रकारेण वर्तते इत्यर्थः. तत्र शक्तिः कः पदार्थः इति प्रथमं चिन्त्यते. शक्तिः कः पदार्थः इति प्रश्ने प्रथमं नैयायिकानां मते शक्तिः उच्यते. नैयायिकानां मते एवं शक्ति निर्वचनम्. अत्र नैयायिकाः अस्मात् शब्दात् अयमर्थो बोद्धव्यः इत्याकार इदं शब्दम् इमम् अर्थं बोधयतु इत्याकार वा ईश्वरेच्छा शक्तिः संकेतः स एव सम्बन्धः इति. ईश्वरेच्छा शक्तिः ईश्वरेच्छैव संकेतः ईश्वरेच्छैव सम्बन्धः इति नैयायिकानां मतम्. अत्र तार्किकाः इत्युक्त्वा इत्याहुः इत्यनेन तस्य सम्बन्धः. नैयायिकाः तार्किकाः एवम् आहुः. किम् आहुः? ईश्वरेच्छा संकेतः स एव शब्दार्थयोः सम्बन्धः स एव शक्तिः इति. तत्र ईश्वरेच्छायाः स्वरूपम् उच्यते. अस्मात् शब्दात् अयमर्थो बोद्धव्यः इत्याकार. आकार इत्यनेन स्वरूपत्वम् उच्यते. इत्याकार इति स्त्रीलिङ्गम् ईश्वरेच्छायाः स्त्रीलिङ्गत्वात्. तथा च अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति ईश्वरेच्छा. खडशब्दात् कम्बुग्रीवादिमान् पदार्थः बोद्धव्यः इति ईश्वरेच्छा. पुनरपि इदं पदम् इमम् अर्थं बोधयतु इति ईश्वरेच्छा. इदं पदम् इमम् अर्थं बोधयतु इति ईश्वरेच्छा. इदं पदं खडपदम् इमम् अर्थं बोधयतु कम्बुग्रीवादिमत् पदार्थं बोधयतु इत्याकार ईश्वरेच्छा. तथा च ईश्वरेच्छायाः द्विप्रकारकत्वम् उक्तम्. अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति इदं पदम् इमम् अर्थं बोधयतु इति च प्रकारद्वयम् उक्तं. तत्र ईश्वरेच्छायाः तस्य किं प्रयोजनम् इति चेत् तत्र ईश्वरेच्छा शब्दप्रकारक अर्थविशेषिका भवति. अर्थप्रकारक शब्दविशेषिका च भवति. ईश्वरेच्छायाम् अर्थः विशेष्यं शब्दः प्रकारम् इति रूपेण ईश्वरेच्छा स्यात्. शब्दः विशेष्यः
अर्थः प्रकारः इति रूपेणापि ईश्वरेच्छा स्यात्। तदुक्तं शब्दप्रकारक अर्थविशेषिक ईश्वरेच्छा अर्थप्रकारक शब्दविशेषिक ईश्वरेच्छा च जायते। ईश्वरेच्छा द्विप्रकारेण जायते शब्दस्य विशेष्यत्वेन अर्थस्य विशेषणत्वेन वा अर्थस्य विशेष्यत्वेन शब्दस्य विशेषणत्वेन वा शब्दस्य विशेष्यत्वेन अर्थस्य विशेषणत्वेन वा इति द्विप्रकारेण जायते। तत्कथम्? अस्मादलक्षणात् अस्मात् शब्दादयमर्थो बोद्धव्यः इदं पदमिममर्थं बोधयतु इति उक्तलक्षणात् कथं तादृश अर्थस्य प्रतीतिः इति चेत् प्रथमान्तमुख्यविशेष्यकत्वं नैयायिकानां मते। नैयायिकानां मते प्रथमान्तस्य मुख्यविशेष्यत्वं। तथा च अस्मात् शब्दात् अयमर्थो बोद्धव्यः इत्युक्ते अयमर्थः इति प्रथमान्तम्। अस्मात् शब्दात् अयमर्थो बोद्धव्यः इत्युक्ते अयमर्थः इति प्रथमान्तम्। तथा च तस्य विशेष्यत्वं। तथा च अर्थविशेष्यक इच्छा ईश्वरेच्छा शब्दप्रकारक अर्थविशेष्यक। द्वितीये तु इदं पदम् इमम् अर्थं बोधयतु इत्युक्तौ इदं पदम् इति प्रथमान्तम् तस्य विशेष्यत्वं। तथा च अर्थप्रकारक शब्दविशेष्यकः विशेष्यिका ईश्वरेच्छा। एवं ईश्वरेच्छायाः द्वैविध्यम्। ईश्वरेच्छा शक्तिः तस्य सा ईश्वरेच्छा द्विप्रकारेण उक्तः। अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति इदं पदम् इममर्थं बोधयतु इति च तत्र प्रथमलक्षणात् अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति प्रथमलक्षणात् शब्दप्रकारक अर्थविशेष्यका भवति ईश्वरेच्छा। द्वितीयात् इदं पदम् इममर्थं बोधयतु इत्यत्र च अर्थप्रकारक शब्दविशेषिका भवति ईश्वरेच्छा। तादृश ईश्वरेच्छा सङ्केतः सम्बन्धः स एव शक्तिः। कुतः? लाघवादित्युच्यते। कथं लाघवत्वम्? ईश्वरः एव एक एव। अतः ईश्वरेच्छायाः अपि एकत्वं स्यात्। अतः बहूनाम् इच्छापेक्षया ईश्वरेच्छायाः एकत्वात् ईश्वरेच्छायाः सङ्केतत्वकथने अथवा शक्तित्वकथने लाघवं वर्तते। पुनरपि सङ्केतः सम्बन्धात् भिन्नः शक्तिः सम्बन्धात् भिन्नः इत्युक्तौ सम्बन्धरूप शब्दत्वम् एवं शक्तित्वरूपं सङ्केतत्वं शक्तित्वं सम्बन्धत्वं शक्तित्वम् इति बहुषु द्रव्येषु शक्तिः स्वीकर्तव्या। अत्र तु किं सम्बन्ध एव शक्तिः इति एकस्य पदार्थस्य एव ज्ञानम् आवश्यकं। सम्बन्ध एव शक्तिः इत्युक्तौ सम्बन्धरूपस्य एकस्यैव पदार्थस्य ज्ञानम् आवश्यकं। न तु भिन्नभिन्नरीत्या अयं सम्बन्धः इयं शक्तिः इत्यादि रीत्या बहूनां ज्ञानं न आवश्यकम् इति तत्रापि लाघवं वर्तते। एवं नैयायिकानां मते ईश्वरेच्छाशक्तिः इत्युक्त्वा तत्र कश्चन दोषः वर्तते इति आशङ्का जायते। कः दोषः इति चेत् तत्र उच्यते शक्तेर्यद्यपि विषयत्वलक्षणः सम्बन्धः पदे अर्थे बोधे च यद्यपि शक्तेः यद्यपि विषयत्वसम्बन्धलक्षणः विषयत्वलक्षणः सम्बन्धः विषयत्वलक्षणः सम्बन्धः विषयत्वरूपः सम्बन्धः शब्दे अर्थे बोधे च वर्तते। शब्दः ईश्वरेच्छायाः विषयो भवति। ईश्वरेच्छा शब्दे वर्तते।
शब्दः ईश्वरेच्छायाः विषयो भवति। ईश्वरेच्छा अर्थेऽपि वर्तते, अतः अर्थोऽपि ईश्वरेच्छायाः विषयः वर्तते, बोधोऽपि ईश्वरेच्छायाः विषयः वर्तते। तथा च अस्तु को दोषः इति चेत् तत्र उच्यते यस्य कस्यापि पदार्थस्य बोधकेन यः वर्तते सः वाचकः भवति। बोधकत्वेन यः वर्तते तथा सः वाचकः भवति। बोध्यत्वेन बोधविषयत्वेन यः वर्तते सः वाच्यः भवति इति अस्माकम् अयं वाचकः अयं वाच्यः इति ज्ञानमिदानीं वर्तते। बोधकत्वेन वर्तमानः वाचकः, बोधविषयः वाच्यः इति ज्ञानमिदानीं वर्तते। वाच्ये वाचके च अथवा शब्दे अर्थे च ईश्वरेच्छा वर्तते, ईश्वरेच्छा तुल्यं वर्तते। बोधः शब्दः ईश्वरेच्छाविषयः, अर्थोऽपि ईश्वरेच्छाविषयः इत्युक्तौ तु पूर्वोक्त वाचकत्वं वाच्यत्वं च न युक्तं भवति। तत्र सङ्करः स्यात् अथवा तत्र अधिव्याप्तिः स्यात् इति चेत् इति पूर्वपक्षः। तत्र समाधानमुच्यते तथापि इति। तथापि बोधनिष्ठजन्यतानिरूपित जनकतावत्वसम्बन्धत्वेन शक्तिविषयो वाचकः। बोधनिष्ठजन्यतानिरूपित जनकतावत्वेन शक्तिविषयः वाचकः इति एवमुच्यते। खडशब्दः श्रुतः। खडशब्दस्य श्रावणप्रत्यक्षं जातं। तत्र किं जायते? खडपदं। खडपदात् ज्ञानं जायते। खडस्य कम्बुग्रीवादिमत्पदार्थस्य ज्ञानं जायते। खडपदात् खडपदार्थस्य ज्ञानं जायते। तदा च खडपदजन्यं भवति ज्ञानं। खडपदजन्यं भवति ज्ञानं। यदि ज्ञानं जन्यं भवति तर्हि तस्य जनकः कश्चित् स्यात्। तद् जनकत्वेन तस्य ज्ञानस्य जनकत्वेन उपस्थितः कः? खडपदं जनकत्वेन उपस्थितं। तादृश जनकदात्वेन रूपेण न केवलं जनकदात्वेन रूपेण जनकतावान् भवति। जनकत्वं कुत्र वर्तते? खडशब्दे वर्तते। तथा च खडशब्दः जनकतावान् भवति। तादृश जनकतावत्वेन शक्तिग्रहणमत्र सः वाचकः। खडशब्दः उच्चारितः, खडशब्दः श्रुतः, खडशब्दात् खडपदार्थस्य ज्ञानं जायते। तथा च पदनिष्ठज्ञानं जायते। घटं पदं ज्ञायते इति ज्ञानं जायते इति ज्ञानं जन्यं भवति। तस्य जनको भवति, जनकः भवति पदम् अथवा शब्दः। तत्र किं वर्तते? जनकतावत्वं वर्तते। शब्दनिष्ठजन्यता, तादृशजन्यतानिरूपिता या जनकता तद्वत्वं कुत्र वर्तते? पदे वर्तते। तथा च पदनिष्ठा या जन्यता तन्निरूपिता या जनकता तद्वत्वं तादृशजनकतावत्वं पदे वर्तते। एवं रीत्या शक्तिवाचकः। एवं रीत्या शक्तिः यत्र वर्तते। कीदृशशक्तिः? जनकतावत्वेन शक्तिः यत्र वर्तते, जनकतावत्वेन शक्तिविषयः यः भवति सः वाचकः। जनकतावत्वेन शक्तिविषयः यः भवति सः शब्दः अथवा वाचकः। तथा च शब्दनिष्ठा या जन्यता तन्निरूपिता या जनकता सा जनकता पदं तज्जनकतावान् भवति। तथा च
പദനിഷ്ഠ ജന്യതാരൂപ ജനകതാവത്വേന ശക്തിവിഷയഃ യഃ ഭവതി പദം ഭവതി. അതഃ പദം അഥവാ ശബ്ദഃ വാചകഃ. വാച്യം കിം? വാച്യഃ കഃ ഇതി ചേത് ബോധവിഷയത്വേന ശക്തിവിഷയോ വാച്യഃ. ബോധവിഷയത്വേന ശക്തിവിഷയഃ. ബോധവിഷയത്വം കസ്യ? ഘടപദസ്യ ജ്ഞാനം ഇദാनीं ജായത്തെ. തഥാ ച ഘടപദസ്യ ബോധവിഷയഃ ഘട ഏവ. താദൃശ വിഷയത്വേന ശക്തിവിഷയത്വം. एवं च घटस्य बोधः जायते. अतः घटस्य विषयता कुत्र वर्तते? घटे वर्तते. तादृश विषयतारूपेण बोध्यविषयतारूपेण घटपदार्थं बोध्यं भवति. बोध्यविषयतारूपेण शक्तिविषयः यः सः वाच्यः. तथा च किमायातं जन्यं प्रति जनकतारूपेण यः वर्तते सः वाचकः. जन्यरूप बोध्यरूप विषयतात्वं यत्र वर्तते सा तत्र किं वर्तते? वाच्यत्वमपि वर्तते. घटबोधः जन्यः. अतः घटबोधस्य घटज्ञानस्य किं वर्तते? वाच्यत्वं वर्तते. घटपदस्य तु तज्जनकत्वात् किं वर्तते? बोधकत्वं वर्तते, वाचकत्वं वर्तते इति. वाच्यवाचकविषये अधिव्याप्तिः नास्ति इत्युच्यते. यद्यपि विषयतारूपसम्बन्धः शब्दे अर्थे च वर्तते तथापि तत्र अधिव्याप्तिः नास्ति, अधिप्रसङ्गः नास्ति. इदानीम् अपरः संशयः. पूर्वमेव उक्तम् अखण्डवाक्यात् शाब्दबोधः जायते इति. इदानीं तु उच्यते पदात् शाब्दबोधः जायते इति. परस्पर वैरुध्यं वर्तते इति. तदेव अत्र उच्यते. यद्यपि प्रथमं शक्तिग्रहो वाक्ये एव तथापि आवापोद्वावाभ्यां शास्त्रकल्पिताभ्यां तत्तद् पदेषु शक्तिग्रहः इत्याहुः नैयायिकाः आहुः. यद्यपि प्रथमं वाक्ये शक्तिग्रहः अखण्डस्फोट एव वाचकः इत्युक्तं तथा च वाक्ये शक्तिग्रहः जातः. वृत्तव्यवहारादपि वाक्ये शक्तिग्रहः जातः. वृत्तव्यवहारः तत्र वृत्तत्वं द्विप्रकारेण भवति. तत्र यं कार्यं प्रति प्रेरयति सः प्रयोजकवृत्तः. यः कार्यं करोति सः प्रयोज्यवृत्तः. वृत्तव्यवहारात् वाक्ये शक्तिग्रहः इत्यस्माभिः पठितं. तत्र वृत्तशब्देन यः कार्यं करोति सः प्रयोज्यवृत्तः. यः तं प्रयोजयति सः प्रयोजकवृत्तः. तयोः व्यवहारेण प्रयोजकवृत्तप्रयोज्यवृत्तयोः व्यवहारेण वाक्ये शक्तिग्रहः इत्युक्तं. तत्कथं? प्रयोजकवृत्तः गाम् आनय इति ब्रवीति. प्रवाचकवृत्तेन गाम् आनय इत्युच्यते. प्रयोज्यवृत्तः गाम् आनयति च. एवं प्रयोजकवृत्तस्य गाम् आनय इति वाक्यं श्रुत्वा प्रयोज्यवृत्तेन कृतं गवानयनं च दृष्ट्वा बालस्य अथवा अव्युत्पन्नस्य किं जायते? गामानय इति वाक्यात् गवानयनरूपस्य अर्थस्य बोधः जायते. गामानय इति वाक्यात् गवानयनरूपस्य अर्थस्य ज्ञानं जायते इति. वाक्यादेव अर्थबोधः इति प्रथमम् उक्तम्. इदानीं तु किमुच्यते? खडशब्दश्रवणे वृत्तिस्मरणं जायते. वृत्तिस्मरणेन च खडशब्दः खडपदार्थे शक्तम् इति ज्ञानं वर्तते. अतः खडपदं खडत्वप्रकारक खडे शक्तम् इति
पदार्थज्ञानं जायते इत्युच्यते। पूर्वं वाक्यादेव अर्थज्ञानं जायते इत्युक्त्वा इदानीं पदात् अर्थज्ञानं जायते इत्युच्यते तर्हि वैपरीत्यं स्यात् इत्युच्यते। तथापि आवावुद्वावाभ्यां पदे शक्तिज्ञानं पदात् अर्थबोधः। आवावुद्वावाभ्यां पदात् अर्थबोधः इति। आवावः यस्य कस्यापि शब्दस्य स्थाने अपरस्य शब्दस्य प्रक्षेपः आवावः। पूर्वं यः शब्दः आसीत् तस्य परित्यागः उद्वावः। तथा च आवावः उद्वावः च वस्तुतः नास्ति, शास्त्रकारकल्पित एव। आवावः पूर्वं कश्चित् पदं तत्र आसीत्, तस्य परित्यागेन पदान्तरं तत्र प्रक्षिप्यते, सः आवावः। विद्यमानस्य पदस्य त्यागः उद्वावः। आवावः उद्वावश्च शास्त्रकारकल्पितः। तेन शास्त्रकारकल्पितेन आवापेन उद्वापेन च अव्युत्पन्नानां शाब्दबोधः जायते। तथा हि प्रथमं गामानय इत्युक्तं, गवानयनं च दृष्टं। तत्र गवानयनस्य बोधं जायते। गामानय इति वाक्यस्य अर्थः अयं भवति इति बोधः जायते। तदनन्तरं प्रयोजकवृत्तेन उच्यते खडमानय इति। खडानयनं च पश्यति। तथा च किं तत्र सञ्जातं, प्रथमं गामानय इत्युक्तम्, इदानीं तु खडमानय इति उच्यते। तथा च द्वितीये वाक्ये गोशब्दस्य खडशब्देन आवावः क्रियते। गोशब्दं परित्यज्य खडशब्दस्य आवावः क्रियते। खडशब्दस्य प्रक्षेपः क्रियते, गोशब्दस्य तु निवृत्तिः। तेन अव्युत्पन्नस्य कीदृशज्ञानं जायते? गोशब्दस्य सास्नालाङ्गूलादिमत् पदार्थः अर्थः, खडशब्दस्य कम्बुग्रीवादिमान् पदार्थः अर्थः इत्यादिरूपेण पदार्थज्ञानमपि भवति। यद्यपि प्रथमं वाक्यार्थज्ञानं जातं, वाक्ये एव शक्तिग्रहः सम्पादितः, तथापि गोपदस्य परित्यागः, खडपदस्य आवावः, प्रक्षेपः इत्यादिरीत्या आवावुद्वावाभ्यां पदे अपि शक्तिग्रहः, पदस्य अपि अर्थबोधकत्वम् उक्तम् इति न कोऽपि विरोधः इत्युच्यते। नैयायिकानां मते एवम् उक्तम्, अस्माकं मते आवावः प्रक्षेपश्च नास्ति, का शास्त्रकारकल्पितत्वमेव तत्र वक्तव्यम् इति निश्चयः इत्याहुः। एवं नैयायिकाः तार्किकाः आहुः। किमाहुः? अस्मात् शब्दादयमर्थो बोद्धव्यः इति ईश्वरेच्छा, इदं पदम् इममर्थं बोधयतु इति वा ईश्वरेच्छा शक्तिः इति। स एव सम्बन्धः इति च, शक्तिरेव सम्बन्धः। शक्तेः पृथक् सम्बन्धत्वं नास्ति, पदार्थद्वयं न स्वीक्रियते, एक एव पदार्थः स्वीक्रियते इत्युक्तम्। तन्न इत्युच्यते। इदं नैयायिकानां मतं न युक्तं। कुतः न युक्तम्? इच्छायाः सम्बन्धिनोः नियामकत्वभावेन सम्बन्धत्व असम्भवात्। इच्छायाः सम्बन्धिनोः आश्रयदानियामकत्व अभावेन सम्बन्धत्व असम्भवात्। इच्छायाः सम्बन्धत्व अभावात् इदं न युक्तम् इति। इच्छायाः शक्तित्वम् उक्तम्, इच्छायाः सम्बन्धत्वम् उक्तम्। इच्छायाः सम्बन्धत्व अभावात् पूर्वोक्तं नैयायिकैः उक्तं न युक्तम्। कुतः? सम्बन्धत्वे सिद्धे तदनन्तरमेव शक्तिः सिद्ध्यति, सम्बन्धत्वं विना शक्तिः न भवति। अतः ईश्वरेच्छायाः प्रथमं सम्बन्धत्वं वक्तव्यं, तदनन्तरमेव तत्र शक्तिः इति स्वीकर्तव्यं।
सम्बन्धत्वमेव नास्ति इत्यर्थः इत्युच्यते। सम्बन्धत्व अभावात् असम्भवात्। कुतः सम्बन्धत्वम् असम्भवः? सम्बन्धिनोः आश्रयतानियामकत्व असम्भवात्। यत्र आश्रयतानियामकत्वं वर्तते तत्रैव सम्बन्धत्वम्। आश्रयतानियामकत्वं कस्य आश्रयतानियामकत्वं? सम्बन्धिनोः। सम्बन्धि अस्मात् शब्दात् अयमर्थो बोद्धव्यः इत्युक्ते शब्दः अर्थः च सम्बन्धिनौ। शब्दः अर्थः च सम्बन्धिनौ। तयोः आश्रयतानियामकत्वरूप आश्रयतानियामकत्वं नास्ति। आश्रयतानियामकत्व असम्भव एव वर्तते। अतः सम्बन्धत्वमेव नास्ति। आश्रयतानियामकत्वं तत्र असम्भवः इत्युच्यते। ततः पश्चात् सम्बन्धो नाम कः इत्युक्त्वा तदनन्तरं वक्ष्यामि। तदानीमेव स्पष्टं भविष्यति। तदर्थं सम्बन्धस्य लक्षणम् उच्यते। सम्बन्धो हि सम्बन्धिद्वयभिन्नत्वे सति दिष्टत्वे च सति आश्रयता विशिष्टबुद्धिनियामकः इति। सम्बन्धः हि सम्बन्धस्य लक्षणम् उच्यते। सम्बन्धः हि इति प्रसिद्धः। सम्बन्धस्य एवंविधलक्षणं प्रसिद्धं। कीदृशं लक्षणं? सम्बन्धो हि सम्बन्धिभ्यां भिन्नौ दिष्टौ द्वयोः तिष्ठतीति दिष्टः। सम्बन्धी दिष्टः। सम्बन्धिनी तिष्ठति, द्वयोरपि तिष्ठति। विशिष्टबुद्धिनियामकश्च। विशिष्टबुद्धिनियामकश्च सम्बन्धो हि सम्बन्धिभ्यां भिन्नः दिष्टः विशिष्टबुद्धिनियामकश्च। आश्रयता सम्बन्धेन विशिष्टबुद्धिनियामकश्च। तत्र उदाहरणमपि उच्यते। संयोगः कश्चन सम्बन्धः अत्र उच्यते। संयोगः सम्बन्धः। संयोगरूप सम्बन्धश्च तत्र उदाहरणं भवति भूतलं घटवत्। भूतलं घटवत् इत्युच्यते। तत्र घटभूतलयोः संयोगः सम्बन्धः। तत्र सम्बन्धिनौ घटभूतलौ। संयोगरूपसम्बन्धः घटभूतलाभ्यां भिन्नः। कुतः घटभूतलाभ्यां भिन्नः? घटः न संयोगः, भूतलमपि न संयोगः। तथा च संयोगरूपसम्बन्धः सम्बन्धिभ्यां घटभूतलाभ्यां भिन्नः। तथापि दिष्टो भवति। द्वयोः तिष्ठति। घटे तिष्ठति, भूतले च तिष्ठति। संयोगः घटे वर्तते, कुत्रापि वर्तते, भूतलेपि वर्तते। न एकस्मिन् वस्तुनि सम्बन्धः भवति, द्वयोरेव संयोगः भवति। अतः संयोगरूपः सम्बन्धः घटे वर्तते, भूतलेपि वर्तते। तदनन्तरं घटपदं संयोगाश्रयः भूतलं। घटसंयोगाश्रयः भूतलं। घटनिरूपित संयोगाश्रयः भूतलम् इति विशिष्टबुद्धिनियामकत्वं च अत्र वर्तते। घटनिरूपित संयोगवान् भवति भूतलम् इति विशिष्टज्ञानं तत्र वर्तते। एतादृशं ज्ञानं, तादृशं वृत्तिविशिष्टज्ञानं कीदृशज्ञानं? यथा घटनिरूपित आश्रयतावत्वं भूतले वर्तते, घटनिरूपित आश्रयवान् भूतलम् इति विशिष्टबुद्धिजनकत्वं वर्तते। तद्वत् विशिष्टबुद्धिजनकत्वम् अस्मात् शब्दादयमर्थः ईश्वरेच्छायाः नास्ति। तादृशं नियामकत्वम् ईश्वरेच्छायाः नास्ति। अतः ईश्वरेच्छायाः सम्बन्धत्व असम्भवः। कुतः तादृश ईश्वरेच्छायाः कुतः वृत्त्याश्रयत्वं नियामकत्वं वृत्तिनियामकत्वं कुतः नास्ति इति चेत्
ഘടനിരൂപിത ആശ്രയവാൻ ഭൂതലം ഇതി യഥാ ഉച്യത്തെ തഥാ ഘടനിരൂപിത ആശ്രയവാൻ ഘടശബ്ദഃ ഘടശബ്ദനിരൂപിത ആശ്രയവാൻ ഘടഃ ഇതി ബോധഃ ഇതി വിശിഷ്ടബുദ്ധിഃ കുत्रापि न जायते. अत्र पूर्ववाक्ये खडवद भूतलम् इति वाक्ये खडः भूतलं च सम्बन्धिनौ. अत्र तु अस्मात् शब्दादयमर्थो बोधव्यः इति ईश्वरेच्छा इत्यत्र ईश्वरेच्छा यदि सम्बन्धः तर्हि तत्र सम्बन्धिनौ खडः खडपदार्थश्च खडः खडपदार्थश्च सम्बन्धिनौ. तत्र किं नास्ति, तत्र एतादृश खडनिरूपित इच्छावान् खडनिरूपित इच्छा अत्र सम्बन्धः, ईश्वरेच्छा सम्बन्धः. तस्य सम्बन्धिनौ खडः खडपदार्थश्च. खडपदम् ईश्वरेच्छावान् केवलम् इच्छावान् इत्यस्तु. खडपदार्थनिरूपित इच्छावान् भवति खडः. एवं खडनिरूपित इच्छावान् भवति खडपदार्थः. तदेव अत्र उक्तं. खडः इच्छावान् इति वा खडपदार्थः इच्छावान् इति वा नास्ति इति उच्यते. तस्य अयम् आशयः इच्छायाः सम्बन्धस्य सम्बन्धिनौ खडः खडपदार्थः च भवति. तत्र उभयत्रापि खडनिरूपित इच्छावान् खडपदार्थः इति वा खडपदार्थनिरूपित इच्छावान् खडः इति वा कस्यापि बोधः न जायते. तत्र इच्छावत्वं नास्ति. कुतः? इच्छा नाम आत्मगतः गुणः. तत्र तद् कुत्र नास्ति? खडे वा खडपदार्थे वा नास्ति. खडपदार्थः खडः च जडपदार्थौ. अतः तत्र किं नास्ति? इच्छावत्वं नास्ति. इच्छायाः आत्मनिष्ठत्वात् तादृशस्य गुणस्य जडपदार्थे न सम्भवः. अतः खडनिरूपित इच्छावान् भवति खडपदार्थः, खडपदार्थनिरूपित इच्छावान् भवति खडः इत्युभयप्रकारेणापि तत्र किं नास्ति? विशिष्टबुद्धिनियामकत्वं नास्ति. अतः ईश्वरेच्छायाः सम्बन्धत्वमेव नास्ति. सम्बन्धत्व अभावात् तस्य शक्तित्वमपि नास्ति. नैयायिकानां मते सम्बन्धः एव शक्तिः. अत्र ईश्वरेच्छायाः सम्बन्धत्वं नास्ति. सम्बन्धत्वाभावात् तस्य शक्तिरपि नास्ति. शक्तिः इति तस्य व्यवहारः नास्ति. तस्मात् अनन्तरं वैयाकरणस्य मते शक्तिः कः पदार्थः इत्युच्यते. तस्मात् पदपदार्थयोः सम्बन्धान्तरमेव शक्तिः वाच्यवाचकभाव अपरपर्याय. तस्मात् एवं नैयायिकानां मते उक्तस्य ईश्वरेच्छायाः सम्बन्धत्वाभावात् शक्तित्व अभावात् सम्बन्धत्वाभावात् शक्तित्वाभावः. तस्मात् कारणात् अन्या शक्तिः वक्तव्या, अन्यः सम्बन्धः वक्तव्यः इति. नैयायिकानां मते उक्तस्य ईश्वरेच्छायाः सम्बन्धत्वं नास्ति, अतः तस्य शक्तित्वमपि नास्ति. अतः का शक्तिः, शक्तिपदार्थः कः इति वैयाकरणमतेन उच्यते. तस्मात् ईश्वरेच्छायाः शक्तित्वाभावात् पदपदार्थयोः सम्बन्धान्तरमेव शक्तिः. पदपदार्थयोः सम्बन्धान्तरम्, अन्यः सम्बन्धः सम्बन्धान्तरं, सम्बन्धान्तरमेव शक्तिः. कः सः सम्बन्धान्तरः? वाच्यवाचकभाव अपरपर्यायः. वाच्यवाचकभाव अपरपर्यायः. वाच्यवाचकपदेन गृहीतुं शक्यः कश्चन सम्बन्धः, स एव शक्तिः इति. वाच्यवाचकभाव अपरपर्यायः वाच्यवाचकशब्देन ज्ञातुं शक्यः कश्चन सम्बन्धः वर्तते.
വാച്യവാചകഭാവ പ്രതിപാദ്യः വർത്തते താദൃശः सम्बन्धः वाक्यवाचकभाव अपरपर्याय वाच्यवाचकशब्देन प्रतिपादयितुं शक्यः कश्चन सम्बन्धः वर्तते स सम्बन्ध एव शक्तिः। तथा च वैयाकरणानां मते शक्तिपदार्थः कः? वाच्यवाचकभावः शक्तिः इत्युक्तं भवति। वाच्यवाचकभावः शक्तिः। खडपदार्थः वाच्यः, खडपदं वाचकम् इति वाच्यवाचकभावः शक्तिः। तत्र सम्बन्धत्वं युक्तं सम्बन्धत्वं तदनन्तरम् एवं शक्तित्वमुक्त्वा तद्ग्राहकं च इतरेतराध्यासमूलकं तादात्म्यं स एव शक्तिः। स एव शक्तिः। तादात्म्यमेव सम्बन्धः न शक्तिः। तादात्म्यमेव सम्बन्धः। तद्ग्राहकं वाच्यवाचकभावसम्बन्धग्राहकम् इतरेतराभ्यासमूलकम् इतरेतराभ्यासः मूलं कारणं यस्य सः तादृशं तादात्म्यं सम्बन्धः। तथा च वाच्यवाचकभावः शक्तिः तादात्म्यं सम्बन्धः। तादात्म्यं कथं गृह्यते? इतरेतर अध्यासात् गृह्यते। अध्यासो नाम अन्यस्मिन् अन्यधर्म आरोपः। अध्यासः अन्यस्मिन् अन्यधर्म आरोपः। शब्दार्थयोः अन्यस्मिन् अन्यतर आरोपः अन्य आरोपः शब्दार्थयोः मिथः अध्यासः। तत्र च एवम् अध्यासे स्वीकृते यः शब्दः सः अर्थः, यः अर्थः सः शब्दः, अर्थाद् अभिन्नः शब्दः, शब्दाद् अभिन्नः अर्थः इति उभयनिरूपित उभयवान् इति। तदत्र उच्यते उभयनिरूपित तादात्म्यवान् उभयः। उभयनिरूपित तादात्म्यवान् उभयः। अर्थनिरूपित अर्थनिरूपित तादात्म्यवान् शब्दः, शब्दनिरूपित तादात्म्यवान् अर्थः इति उभयनिरूपित तादात्म्यवान् उभयः इति वक्तुं शक्यते। इदं किमर्थमुक्तम्? इदानीं नैयायिकानाम् ईश्वरेच्छाशक्तिः इत्युक्तौ ईश्वरेच्छायां किं वक्तुं न शक्यते? अर्थनिरूपित इच्छावान् शब्दः इति वा शब्दनिरूपित इच्छावान् अर्थः इति वा न वक्तुं शक्यते। अर्थनिरूपित इच्छावान् शब्दः इति वा शब्दनिरूपित इच्छावान् अर्थः इति वा न वक्तुं शक्यते। अतः तत्र विशिष्टबुद्धिनियामकत्वं नास्ति। विशिष्टबुद्धिनियामकत्वं नास्ति इत्युक्तम्। अत्र तु तादात्म्यं सम्बन्धः इत्युक्तौ तु अर्थनिरूपित तादात्म्यवान् शब्दः, शब्दनिरूपित तादात्म्यवान् अर्थः इति उभयनिरूपित तादात्म्यत्वम् उभयत्रापि वर्तते इति विशिष्टबुद्धिजनकत्वात् अत्र किं वर्तते? तादात्म्यस्य सम्बन्धत्वं वर्तते इति। ईश्वरेच्छायाः तादात्म्यस्य अयं विशेषः। शब्दनिरूपित तादात्म्यवान् अर्थः, अर्थनिरूपित तादात्म्यवान् शब्दः इति च वक्तुं शक्यते इति। अतएव उच्यते यः अर्थः स एव शब्दः इति। अथ इदं वक्तव्यं। नैयायिकैः उक्तं सम्बन्ध एव शक्तिः। तत्र किं नास्ति? शक्तिनियामकः अपरः सम्बन्धः नास्ति। शब्दार्थयोः यः सम्बन्धः ईश्वरेच्छा सम्बन्धः, सा ईश्वरेच्छा एव शक्तिः। शक्तेः पृथक् अन्यः सम्बन्धः नास्ति। शक्तेः पृथक् शक्तिनियामकत्वरूपेण वर्तमानः अन्यः सम्बन्धः नास्ति इत्युक्तम्। वैयाकरणैः तु इदानीम् उक्तं वाच्यवाचकभावः शक्तिः
തദ്ഗ്രാഹകസങ്കേതഃ ഇതരേതര അധ്യാസഃ തത്ര താദാത്മ്യം ഇതരേതര അധ്യാസേന യാത് ഗൃഹീതും ശക്യത്തെ താദൃശ താദാത്മ്യം സംബന്ധഃ ഇതി ച ഉക്തം. एवं च अत्र पदार्थत्रयं वर्तते. वाच्यवाचकभावः शक्तिः, सङ्केतः अध्यासरूपः सङ्केतः, तदेव इदम् इत्यादिरीत्या अध्यासरूपः सङ्केतः तद्ग्राह्यः तेन निष्पन्नं तादात्म्यं सम्बन्धः इति. एवं शक्तेः पृथक् अन्यस्य सम्बन्धस्य आवश्यकत्वम् अस्ति वा न वा इति अत्र विचार्यते. शक्तेः पृथक् अन्यस्य सम्बन्धत्वम् आवश्यकं वा न वा. शब्दार्थयोः कश्चन सम्बन्धः वर्तते. स सम्बन्ध एव शक्तिः अस्तु. भिन्नस्य सम्बन्धस्य ग्रहणे किं प्रयोजनम् इति तदेव अत्र उच्यते. शक्तेरपि कार्यजनकत्वे सम्बन्धस्यैव नियामकत्वात्. शक्तेरपि कार्यजनकत्वे सम्बन्धस्य नियामकत्वं तथा च शक्तिनियामकत्वेन कश्चन सम्बन्धः आवश्यकः. शक्तिनियामकत्वेन कश्चन सम्बन्धः आवश्यकः. तत्र उदाहरणमुच्यते दीपादिगता इति. गदा प्रकाशकत्वशक्तावपि आलोकविषयसम्बन्धे सत्येव वस्तुप्रकाशकत्वं न अन्यथैति दृष्टत्वात् इति लौकिकः दृष्टान्तः उच्यते. दीपस्य प्रदीपस्य वस्तुप्रकाशकत्वशक्तिः वर्तते. तदा वस्तुप्रकाशकशक्तिः दीपे एव वर्तते. तथापि यत्र कुत्रचित् दीपः तिष्ठति, अन्यत्र कुत्रापि वस्तु पुस्तकादि तिष्ठति, तत्र दीपस्य प्रकाशकत्वशक्तिः नास्ति. कुत्रचित् अन्यत्र विद्यमानं वस्तुं प्रति दीपस्य किं नास्ति, प्रकाशकत्वशक्तिः नास्ति. किम् आवश्यकम्, अस्य वस्तुनः यस्य वस्तुनः प्रकाशकत्वम् आवश्यकं तस्य वस्तुनः दीपेन सह सम्बन्धः आवश्यकः. तादृशसम्बन्धत्वे शक्त्येव दीपस्य वस्तुप्रकाशकत्वं भवति. तादृशसम्बन्धः अत्र उच्यते शक्तेः पृथक् इति. दीपस्य वस्तुनः च संयोगसम्बन्धः. तादृशसम्बन्धः यद्यस्ति तदानीमेव दीपस्य वस्तुप्रकाशकत्वरूपं कार्यं तदानीमेव जायते. तथा च यथा वस्तुप्रकाशकत्वरूपशक्तिः दीपे वर्तते तथापि दीपस्य वस्तुना सह संयोगाभावे शक्ति कार्यं जनयितुं शक्तिः न समर्था. कार्यं जनयितुं प्रकाशरूप वस्तुप्रकाशरूप कार्यं जनयितुं शक्तिः न समर्था भवति. वस्तुनः दीपेन सह सम्बन्धे सत्येव दीपस्य वस्तुप्रकाशकत्वशक्तिः वस्तुं प्रकाशयति, पदार्थं प्रकाशयति. तद्वत् अत्रापि शक्तेः शब्दः अर्थश्च. तत्र शब्दार्थयोः मिथः कश्चन सम्बन्धे सत्येव शक्तेः वाच्यवाचकभावरूप शक्तेः बोधजनकत्वं कदा एव स्यात्, अपरस्य सम्बन्धस्य विद्यमानत्वे एव स्यात्. सम्बन्ध एव शक्ति नियामकः भवति. शक्तिः कुत्रचित् अस्ति इति कृत्वा कार्यं न जायते. कार्यजनकत्वे नियामकत्वम् आवश्यकं. कार्यजनकत्वे शक्तेः कार्यजनकत्वे नियामकं च कः भवति, सम्बन्ध एव भवति. अतः शक्तेः पृथक् सम्बन्धान्तरम् आवश्यकम् इति तादात्म्यं सम्बन्धः. दीपादिगतप्रकाशकत्वशक्तावपि
ആലോകവിഷയ സംബന്ധേ, ആലോകവിഷയ സംബന്ധേ ദീപ വസ്തു സംബന്ധേ സത്യേവ വസ്തുപ്രകാശകത്വം ന അന്യഥാ ഇതി ദൃഷ്ടത്വാത് ഏവമേവ ഭവതി ശബ്ദവിഷയേവി ഇതി ഹരികാരികാം നിർദ്ദിശ്യ ഉച്യത്തെ. വസ്തുപ്രകാശകത്വം അത്ര വസ്തുപ്രകാശകത്വം ഘടശബ്ദേ ഉച്ചാര്യതേ ഘടപദാർത്ഥ ബോധകത്വം. വസ്തുപ്രകാശകത്വം ഘടപദാർത്ഥ ബോധകത്വം യദ്യപി ഘടപദസ്യ ഘടപദാർത്ഥബോധകത്വശക്തി വർത്തതെ തഥാപി തത്ര നിയാമകത്വേന കശ്ചന സംബന്ധഃ ആവശ്യകഃ. താദൃശസംബന്ധേ സത്യേവ ഘടപദാർത്ഥസ്യ ബോധഃ ഭവതി. ശക്ത്യാ കാര്യം ജായത്തെ, ബോധരൂപം കാര്യം ജായത്തെ. താദൃശസംബന്ധഃ അഭേദഃ അഥവാ താദാത്മ്യം ഇതി. ഉക്തം ച ഹരിണ, ഉക്തം ച ഹരിണ ഏതത് ഹരിണാപി ഉക്തം. ഏതത് കിം? വസ്തുപ്രകാശകത്വം അഥവാ ശക്തിജനകത്വം. ശക്തിജനകത്വായ ശക്ത്യാ കാര്യപ്രതിപാദനായ കാര്യബോധനായ അപരഃ സംബന്ധഃ ആവശ്യക ഇതി ഹരിണാപി ഉക്തം. ഉപകാരസ്യ യത്ര അസ്തി ധർമ്മസ്തത്ര അനുഗമ്യത്തെ. ഉപകാരഃ യത്ര അസ്തി തത്ര ധർമ്മഃ അനുഗമ്യത്തെ. ഉപകാര, ഉപകാരശബ്ദസ്യ ഉപകാരകഃ ഇത്യർത്ഥഃ. ഉപകാരകഃ ഉപകാരസ്വരൂപः. ഉപകാരः ഉപകാരകः യः ഉപകാരകം ഭവതി ഉപകാരസ്വരൂപः സംബന്ധः. ഉപകാരസ്വരൂപः സംബന്ധ एव. താദൃശः ഉപകാരസ്വരൂപः ഉപകാരകः സംബന്ധः യത്ര അസ്തി തത്ര ധർമ്മः അനുഗമ്യത്തെ. ധർമ്മः ശക്തിः അനുഗമ്യത്തെ അനുമീയത്തെ. തഥാ ച ശക്തിः കാര്യം ദൃഷ്ട്വാ ശക്തിः കാര്യം ജനയതി. കിം ജനയതി? ജ്ഞാനം ജനയതി, ബോധം ജനയതി. തഥാ ച ബോധഃ കാര്യം ശക്തിः തത്ര വർത്തते. ശക്തിനിയാമകത്വം തു കസ്യ വർത്തते? പദസംബന്ധസ്യ വർത്തते. തഥാ ച വാച്യവാചകഭാവാത് ഭിന്നഃ താദാത്മ്യരൂപ സംബന്ധഃ യത്ര അസ്തി തത്ര ശക്തി കാര്യം ജനയതി. തത്ര ശക്തി കാര്യം ജനയതി. കീദൃശം കാര്യം ജനയതി? ശാബ്ദബോധരൂപം കാര്യം ജനയതി. തഥാ ച ശാബ്ദബോധരൂപം കാര്യം ദൃഷ്ട്വാ ശക്തി അനുമീയത്തെ. ശാബ്ദബോധരൂപം കാര്യം ദൃഷ്ട്വാ ശക്തി അനുഗമ്യത്തെ. ശക്തി അനുഗമ്യത്തെ. തത്ര ശക്തി യഥാ ശബ്ദബോധരൂപം കാര്യം ജനയതി സംബന്ധത്വേ സത്യേവ. കുതഃ സംബന്ധഃ ഉപകാരകः ഭവതി. ഉപകാരകः ഭവതി ഉപകാരസ്വരൂപः ഭവതി. ഉപകാരം തത്ര കരോതി ഇത്യർത്ഥः. ശബ്ദബോധവിഷയെ ശക്ത്യാः വിഷയെ ഉപകാരം കരോതി. അയമർത്ഥ ഏവ തത്ര അത്ര ഉച്യത്തെ. ഉപകാരः ഉപകാരയോः ബോധശക്ത്യോः ഉപകാരസ്വഭാവः. ഉപകാരः इति कारिकायां यदुक्तं तस्य अर्थः उच्यते. उपकारः उपकारस्वरूपः. इदमेव पूर्वमुक्तम्. उपकारकः उपकारस्वरूपः. कुत्र तत्र उपकारयोः उपकार्यः अत्र बोधः. उपकारः शब्दः अत्रैव उच्यते. उपकारयोः बोधशक्त्योः मध्ये उपकार्यः बोधः उपकारकः शक्तिः. तयोः मध्ये अन्यः सम्बन्धः.
अन्यः सम्बन्धः वर्तते। तादृशसम्बन्धस्यैव शक्तिनियामकत्वं वर्तते। शक्तिनियामकत्वं वर्तते। तत्र उच्यते सम्बन्धो यत्र अस्ति तत्र धर्मः शक्तिः कार्यं दृष्ट्वा अनुमीयते। सम्बन्धः यत्र वर्तते तत्रैव शक्तिः अनुमीयते। कथमनुमीयते? कार्यं दृष्ट्वा अनुमीयते। सम्बन्धत्व अभावे कार्यं दृष्ट्वा शक्तिः शक्तिम् अनुमातुं न शक्यते इत्यर्थः। उपकार्योपकारकयोः मध्ये बोधशक्त्योः मध्ये शक्तिः यदा बोधं जनयति तदानीं तत्र कश्चन सम्बन्धः आवश्यकः। स सम्बन्धः एव नियामकः। अत्र शक्तिः कार्यं जनयति इत्यत्र नियामकः। अथवा कार्यं दृष्ट्वा एव अस्य एतादृशशक्तिः अस्ति इति वक्तुं शक्यते। उदाहरणान्तरं तत्र वक्तुं शक्यते। अग्निः पदार्थान् दहति। तद्दृष्ट्वा अस्माकं कीदृशबोधः जायते? अग्नौ दाहकत्वशक्तिः वर्तते। परन्तु अग्नेः दाहकत्वशक्तिः दाहरूपं कार्यं कदा जनयति? एतसः अग्न्या सम्बन्धे सत्येव जनयति। अग्नेः दाहकत्वशक्तिः वर्तते। कथं ज्ञातम्? अग्निः पदार्थान् दहति। तद्दृष्ट्वा अस्माकं एतादृशं ज्ञानं जायते। वह्नेः दाहकत्वशक्तिः अस्ति इति ज्ञायते। तथापि यदि एतसा सह अग्नेः सम्बन्धः नास्ति तर्हि तत्र यद्यपि दाहकत्वशक्तिः अस्ति तथापि दाहकत्वरूपं कार्यं न जनयति। तथा च दाहकत्वरूपं कार्यं दृष्ट्वा अस्माभिः दाहकत्वशक्तिः अनुमीयते। तद्वत् अत्रापि बोधकत्वरूपं कार्यं दृष्ट्वा शब्दस्य बोधकत्वशक्तिः अस्ति इति अनुमीयते। बोधरूपं कार्यं दृष्ट्वा शब्दस्य किं वर्तते? अर्थबोधकत्वशक्तिः अस्ति इति बुध्यते। परन्तु यथा एतसा सम्बन्धाभावे वह्नेः दाहकत्वशक्तिः न प्रकाशते तद्वत् अत्रापि शब्दार्थयोः अपरस्य सम्बन्धस्य अभावे शक्तेः भिन्नस्य अपरस्य सम्बन्धस्य अभावे किम् अनुमातुं न शक्यते? शब्दस्य अर्थबोधकत्वशक्तिः अस्ति इति अनुमातुं न शक्यते इति शक्तेः पृथक् सम्बन्धत्वम् आवश्यकमिति सिद्धम्। नैयायिकानां मते ईश्वरेच्छैव सम्बन्धः स एव शक्तिः। अस्माकं मते तु तादात्म्यं सम्बन्धः वाच्यवाचकभावः शक्तिः इति। शक्तिः सम्बन्धश्च भिन्न इति उक्तं भवति।